Shri Gurubhyo Namaha Hari Shri Vallabhacharya Virachita Navaratna Stotram कापि न कार्या निवेदितात्मवि कदापीति भगवान्नपि पुष्टिस्तो न करिष्यति लौकिकीं जगतिम् निवेदनं तु स्मर्तव्यं सर्वदा तादृशैर्जनैः सर्वेश्वरश्च सर्वात्मा निजेच्छात करिष्यति सर्वेषां प्रभु संबंधो न प्रत्येकम् इति स्थितिः अतोऽन्य विनियोगेऽपि चिन्ता का स्वस्य सोऽपि चेत् अज्ञानात् अथवा ज्ञानात् कृतम् आत्मनिवेदनम् यै कृष्णसात्कृतप्राणैस्तेषां का परिवेदना तथा निवेदने चिन्ता त्याज्या श्रीपुरुषोत्तमे विनियोगेऽपि सा त्याज्या समर्थो हि हरिस्वतः लोके स्वास्थ्यं तथा वेदे हरिस्तु न करिष्यति पुष्टिमार्गस्थितो यस्मात् साक्षिणो भवता किला सेवाकृतिर्गुरोराज्ञा भादनं वा हरीच्छया अतः सेवा परं चित्तं विदायस्तीयतां सुखम् चित्तोद्वेगं विदायापि हरिर्यद्यत् करिष्यति ततैव तस्य लीलेति मत्वा चिन्तां द्रुतं त्यजेत् तस्मात् सर्वात्मना नित्यं श्रीकृष्णशरणं मम वदद्भिरेवं सततं स्थेयं इत्येव मे मतिः इति श्रीवल्लभाचार्य विरचितं नवरत्नस्तोत्रम् समाप्तम् हरिः ॐ तत्सत्।